येनाक्षरसमाम्नायमधिगं न महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। वयं ह्यः बहुवच् पूर्वपदाठञ् ठच् ठच् ठञ् इति उभयदापि तत्र अस्ति। तत्र पाठभेदः अस्ति इति उक्तं। तावत्पर्यन्तम् अस्माभिः दृष्टं। तदनन्तरं वयम् इदानीम् अग्रे गच्छामः। हितं भक्षाः इति अग्रिमं सूत्रम्। हितं भक्षाः हितं भक्षाः इति तत्र एवमस्ति। तस्य इदम् इति अनुवर्तते। अत्र तस्य इति अनुवर्तते, तदस्य इति अनुवर्तते। अनन्तरं ठक् प्रत्यय ठक् इति विषयः, ठक् अधिकारः ठक् भवति। पुनः तस्य तदस्य इति अनुवृत्तं। तत्र षष्ठी चतुर्थ्या विपरिणम्यते। तदस्य इति हितयोगात् इति। हितयोगात् तदस्मै हितम् इत्यर्थे प्रथमान्तात् हितयोगात्। तत्र यदि तस्मै कस्यचित् एतद् हितम् इत्यर्थे किं भवति? हित योगे अस्य इति षष्ठी अस्ति खलु। अस्य इति षष्ठी अस्ति, तद् अस्मै इति परिवर्तते चतुर्थी रूपेण। तर्हि अस्मै हितम् इति, अस्मै हितम् इत्यर्थे तद्भवति। तदस्य इति अस्ति अनुवृत्ति, परन्तु तदस्य इति तस्य किं भवति? तदस्मै दीयते, तदस्मै हितम् इति। हितयोगात् तद् अस्मै हितम् इत्यर्थे एकनिमेषः इत्यर्थे किं भवति? अस्मै हितम् इत्यर्थे प्रथमान्तात् ठक् स्यात्, यत् हितं भक्षाः चेत् ते स्युः इत्यर्थः। भक्ष विषये हितं भक्षाः इत्यर्थः। तत्र एवमस्ति। पश्यतु एकवारम्। अत्र अस्ति हितयोगात् तदस्मै हितम् इत्यर्थे प्रथमान्तात् ठक् स्यात्, यद् हितं भक्षाः चेत्, अर्थात् भक्षविषयकमस्ति चेत् इत्यर्थः। भक्ष्यवाची, भक्षाः इत्युक्ते भक्ष्यवाची। यदा हितसमानाधिकरण भक्ष्यवाची प्रथमा समर्थप्रातिपदिकात् षष्ठ्यर्थे ठक् स्यात् इत्यर्थः। अपूप, यदा उदाहरणं पश्यतु। अपूपभक्षणं हितं, समानाधिकरणं पश्यतु कथम्। अपूपभक्षणं हितं प्रथमान्तशब्दः। अपूपभक्षणं हितं अस्मै। अपूपभक्षणं हितम् अस्मै इति पक्षार्थे अस्ति। संस्कृतं भक्षाः इतिवत् व्याख्येयम् इति तत्र मनोरमायाम् अस्ति। संस्कृतं भक्षाः इतिवत् व्याख्येयम्, तथा एवं नियमः। तर्हि पश्यतु, पुनरेकवारं पश्यामः। तत्र अनेन अपूपशब्दः अपूपभक्षणे लाक्षणिक इति सूचितं। तर्हि अपूपशब्दः अपूपभक्षणे लाक्षणिकः। अपूपः हितम् इत्यर्थे तु न ठक्। अत्र किमस्ति? अपूपभक्षणम्, अपूपशब्दः अत्र कस्मिन् अर्थे लाक्षणिकः? अपूपभक्षणम् इत्यर्थे अपूपशब्दः लाक्षणिकः। अपूप इति वस्तुविशेषः नास्ति, अपूपभक्षणम् इत्यर्थे भवति। अपूप इति सामान्यः वस्तुविशेषः, पदार्थः। सः अर्थः अत्र नास्ति।
अपूपभक्षणम् इति तत्र व्यवहारः अपूपभक्षणम् इति लाक्षणिकार्थः इति तर्हि अपूपः हितम् इत्युक्ते अपूपः हितं नास्ति अपूपभक्षणं हितं भवति अपूपभक्षणम् इति तत्र अपूपः हितम् इति भिन्नम् अस्ति अपूपभक्षणं हितं मन्ये तत्र अपूप इति शब्दः अपूपभक्षणम् इत्यर्थे लक्षणया प्रयुज्यते इत्यर्थः तथा एवम् अर्थः स्वीकरणीयः इति तस्य आशयः तर्हि यदा यदा वयं वदामः खलु यदा कोऽपि रुग्णः भवति तस्य रुग्णः भवति चेत् तस्मै खिचडी ददातु इति भवति अर्थात् खिचडी भक्षणं हितं तस्मै एवं तथा अर्थः भवति तत्र खिचडी हितं नास्ति खिचडी भक्षणम् अस्मिन् काले तस्य कृते हितं भवति इत्यर्थे एवम् अपूपहितम् अपूपम् अपूपभक्षणं हितम् इत्यर्थे तत्र अस्मै इति आपूपिकः ठक् प्रत्ययः आपूपिकः पुनः किमस्ति अग्रे तदस्मै दीयते नियतम् इति अग्रिमं सूत्रम् आपूपिकः इत्यत्र इदानीं प्रक्रियां न वदामि ठक् प्रत्ययः भवन्तः जानन्ति बहु अभूत् तदस्मै दीयते नियतम् इति तदस्मै दीयते नियतम् तदस्मै दीयते नियतम् इत्यर्थे तत्र किं भवति अग्रभोजनं नियतं दीयते अस्मै इति अग्रभोजनिकः इति उदाहरणं दत्तं तस्य विवरणं पश्यामः तदस्मै दीयते नियतम् इति अस्ति नियतम् इति अत्र दृश्यते अत्र मम तदस्मै दीयते इति नियुक्तम् इति अपरत्र दृश्यते उभयदापि दृश्यते तत्र दृष्टं मया तद् मम मुद्रितपुस्तके नियुक्तम् इति अस्ति PDF मध्ये नियतम् इति अस्ति अत्र एतद् अत्रापि अहं जानामि पाठभेदः अस्ति वा इति परन्तु अहं नियुक्तम् इति पक्षे गच्छामि कारणं मम हस्ते यत् पुस्तकमस्ति तस्य एडिशन् किञ्चित् सम्यक् अस्ति इति कृत्वा अहं नियुक्तम् इति शब्देन सह अग्रे गच्छामि तदस्मै दीयते नियुक्तम् इति अस्ति अर्थात् किमस्ति तत्र मनोरमायां पश्यामः अस्ति तत्र विवरणम् अस्मिन् अर्थे प्रथमान्तात् ठक् इत्यर्थः तद् अस्मै दीयते पश्यतु तत्र पश्यतु अत्रापि एवमेव लिखितमस्ति मनोरमायां पश्यतु नियुक्तम् इति पक्षान्तरम् इति अर्थात् उभयदापि अस्ति नियतम् इत्यपि अस्ति नियुक्तम् इत्यपि अस्ति इति तत्र मनोरमायां नियतम् इत्यर्थः नियुक्तम् इति पाठान्तरं नियतम् अर्थात् समानार्थे प्रयोगः नियतं वा नियुक्तं वा तत्र तत्र समानार्थे प्रयोगः अत्रापि अस्ति पश्यतु नियतम् इत्यर्थः नियुक्तम् इति पक्षान्तरं नियतम् इत्यर्थः अर्थात् अत्रापि एवम् अस्ति यदा पूर्वं ह्यः वयं दृष्टवन्तः तद्वत् अत्रापि पाठभेदः अस्ति नियुक्तम् इत्यपि प्रयोगः अस्ति नियतम् इत्यपि प्रयोगः अस्ति अस्मिन् अर्थे प्रथमान्तात् ठक् इत्यर्थः नियुक्तम् इति पक्षान्तरं नियतम् इत्यर्थः अर्थात् तस्य कः आशयः प्रथमासमर्थप्रातिपदिकात् किं भवति अस्मै नियमपूर्वकं ददाति नियमपूर्वकं ददाति इति नियतम् इत्युक्ते नियमपूर्वकं दीयते नियुक्तं दीयते नियुक्तं दीयते इत्युक्ते नियतं दीयते नियतं दीयते इत्युक्ते नियमपूर्वकं ददाति इत्यर्थे नियमपूर्वकं ददाति इत्यर्थे इत्यर्थे तत्र ठक् प्रत्ययः भवति ठक् प्रत्ययः भवति न ठक् किमस्ति का प्रत्ययः आम् सत्यं ठक् प्रत्ययः भवति अस्तु ठक् प्रत्ययः भवति चेत् तत्र किं भवति तर्हि सूत्रार्थः स्पष्टः
सूत्र तदस्मै दीयते इति प्रथमान्तप्रातिपदिकात् नियतपूर्वकं ददाति इत्यर्थे तत्र प्रत्ययः भवति। यदा उदाहरणम् अग्रभोजनं नियतं दीयते अस्मै। आग्रभोजनिकः आग्रभोजनिकः अग्रभोजनं नाम केचन गृहेपि गणपतराौ जनाः भवन्ति तेषां कृते प्रथमं भोजनं ददाति अन्यथा ते कोलाहलं तादृश प्रथमभोजनं नियमेन तस्मै प्रथमभोजनं दीयते अग्रभोजनम् अहं विनोदार्थम् उक्तवान् तथा तस्य आशयः नास्ति अग्रपूजा अग्रभोजनम् इत्यादिकं भवति नियमानुसारं कस्मैश्चित् प्रथमं भोजनीयं भवति यदा भवन्तः जानन्ति एतद् आषाढ एकादशी इत्यादिकं भवति पण्ढरपुरे अस्ति अग्रपूजा भवति तद् महाराष्ट्रस्य मुख्यमन्त्री गत्वा करोति अग्रपूजा भवति प्रथमपूजा सः करोति एवम् अग्रभोजनमिति श्राद्धेषु तादृश यज्ञकर्मणि तत्र अग्रभोजनम् इति भवति अर्थात् यः केचन निश्चिताः भवन्ति तेषां प्रथमं देयमिति सम्प्रदायः तदेव अग्रभोजनं नियतं दीयते अस्मै इति आग्रभोजनिकः भवति तत्रापि ठक् प्रत्ययः भवति अग्रभोजनशब्दः अग्रभोजनशब्दात् किं भवति ठक् प्रत्ययः आग्र आदिवृत्ति अग्रभोजनिक इति शब्दः भवति श्राणामांसौदनाद् टिठन् इति प्रत्ययः अत्र कश्चन नवीनः प्रत्ययः आगतः टिठन् इदानीं भवन्तः उपविश्य एतत् पश्यन्तु आदितः इदावत्पर्यन्तं कति प्रत्ययाः कीदृशाः आगताः इति एकवारं पश्यतु इदानीं ष्फा ष्फिन् इत्यादिकं वयं विस्मृतवन्तः तत्सर्वं बहु गतजन्मनि पठितवन्तः इति वयं स्मरामः इदानीं गतजन्मनि वयं अपत्याधिकारप्रकरणं कदा पठितवन्तः गतजन्मनि पठितवन्तः इव दृश्यते अस्तु श्राणामांसौदनात् टिठन् इति प्रत्ययः टिठन् ठ इत्येव अवशिष्यते टि इति टिट्ठाणञ् इति सूत्रस्य ङीष् प्रवृत्त्यर्थं तत्र ङीष् प्रवृत्त्यर्थं तत्र पुनः किमस्ति अन्यत् किमपि नास्ति तत्र आदिवृद्धिः न भवति नकार इत्यस्ति तत्र अनन्तरं टकारः तत्र इत् भवति इकारः उच्चारणार्थः अपि इत् भवति ठ इति अवशिष्यते नकारः अपि इत् भवति ठ इति भवति नियतं दीयते अस्मै इति अनुवर्तते अत्रापि नियतं दीयते अस्मै अथवा नियुक्तं दीयते अस्मै यत् पक्षं भवन्तः स्वीकुर्वन्ति तत् तदस्मै दीयते इति अनुवर्तते तर्हि श्राणा इत्युक्ते श्राणा इति किमस्ति श्राणा इत्युक्ते लप्सि यदा वयं यवागु इति वदति खलु यवागु तदस्ति श्राणा नाम यवागु तर्हि श्राणा नियतं ददाति श्राणा अनन्तरं कः शब्दः अपरः प्रथमा समर्थ श्राणा शब्दः मांसौदनम् इत्युक्ते चिकन बिरियानी ओ मांसोदनं नाम तद् भवति खलु मांस प्लस ओदनम् इत्युक्ते भवन्तः चिकन बिरियानी मटन बिरियानी इत्यादि भिन्न भिन्न बिरियानी भवन्ति तत्सर्वं मांसोदनम् इति भवति मांसोदनं शाकोदनं भवति मांसोदनं भवति तत्र मांसोदनं ददाति नियतरूपेण तद् वस्तुतः किमस्ति मांसोदनं भवति इति अस्तु तर्हि स्पष्टमस्ति तत्र नियमितरूपेण पश्यतु अत्र तदस्मै दीयते नियतम् इति श्राणा मांसोदनं च नियतं दीयते तस्मै इत्यर्थे श्राणा यवागुरुष्णिका श्राणा विलेपी तरला च सा इत्यमरः टित्वं ङीपर्थं ङीपुनिवृत्तं
टिट्ठाणजिति ङीप् तत्र स्त्रीलिङ्गे तर्हि पश्यतु कथं रूपं भवति श्राणा नियतं दीयते अस्मै श्राणा नियमपूर्वकं ददाति तस्य अनारोग्यं स्यात् ज्वरः स्यात् तर्हि तस्मै नियतरूपेण निश्चितरूपेण किं ददाति तस्मै श्राणा ददाति श्राणा नियतं दीयते अस्मै इति सः तत्र टिठन् इति अस्ति तत्र टिठन् मध्ये ठप् भवति इण ठ इति भवति किं भवति श्राणा श्राणा ठ श्राणायिक श्राणिक इति रूपं भवति श्राणिक इकारस्य लोपः भवति खलु आकारस्य सोरि आकारस्य लोपः भवति तस्य स्त्रीलिङ्गे तु श्राणिकी इति रूपं भवति कारणं टित् अस्ति टित्तु प्रत्ययः इति कृत्वा टिट्ठाणञ् इति सूत्रेण तत्र ङीपु प्रत्यये श्राणकस्य स्त्रीत्वविवक्षायां श्राणिकी इति रूपं भवति श्राणिकः श्राणिकी इति रूपं ङीपु प्रत्ययः भवति मांसोदनग्रहणं नाम तत्र एवमस्ति सङ्घातविगृहीतार्थम् इति अस्ति सङ्घातविगृहीतार्थम् इति अस्ति मांसोदनग्रहणं सङ्घातविग्रहीतार्थम् इति अर्थात् तत्र मांस इति पृथक् अपि वक्तुं शक्यते ओदनमिति पृथक् वक्तुं शक्यते मांसोदनमिति सङ्गृह्य अपि वक्तुं शक्यते इति तथा यदा वयं राष्ट्रावारपार इति अवारपार इव अवारपार शब्दे वयमेव कृतवन्तः अवार इत्यपि अवारिणः पारिणः अवारपारिणः इति वयं पठितवन्तः एवम् अत्र किमस्ति मांसिकः औदनिकः मांसौदनिकः इति त्रिधा रूपाणि भवन्ति त्रिधापि कर्तुं शक्यते यः केवलं यस्मै मांसः पुल्लिङ्गशब्दः मांसः नियुक्तं दीयते अस्मै इति मांसिकः ओदनं नियतं दीयते अस्मै इति औदनिकः मांसोदनं नियते सः भाग्यवान् अस्ति मांसोदनं नियतं दीयते इति सः मांसौदनिकः किञ्चित् इतोपि टेस्टी प्राप्नुयात् तस्मै तर्हि सः मांसौदनिकः अर्थात् तत्र तस्मै प्रतिदिनं बिर्यानी प्राप्नोति अन्यः केवलं किमपि प्राप्नोति केवलं ओदनं प्राप्नोति मत्सदृशजनाः ओदनिकः इति अस्तु तत्र एवमस्ति मांसौ प्रक्रिया तु समाना अस्ति मांसौदनशब्दात् टिठन् प्रत्ययः मांसौदनशब्दात् टिठन् प्रत्ययः मांसौदनशब्दात् टिठन् प्रत्ययः तत्र एवं भवति ठप् प्रत्यय इकादेशः यथा पूर्वं प्रक्रिया भवति एवं प्रक्रियाः भवन्ति तत्र एकनिमेषः भक्तादनन्यतरस्याम् इति भक्ताद् अण अन्यतरस्यां विकल्पेन भक्तशब्दः भक्ताद् अण अन्यतरस्याम् इति अस्ति तत्र एवमस्ति भक्तशब्दः भक्तशब्दात् किं भवति भक्त इति भात् ओदनमेव
भक्त इति यत् उक्तं तद् भक्तशब्दस्य कः अर्थः यदा भक्तशब्दादेव भवन्तः भात् इति शब्दः निष्पन्नः भक्त इति मूलशब्दः संस्कृतशब्दः तस्मात् मराठीभाषायां वा हिन्दीभाषायां भात् इति भवन्तः वदन्ति तदा भक्तम् अस्मै नियतं दीयते भक्तम् अस्मै नियतं दीयते अर्थात् नियमितरूपेण तस्मै भक्तं दीयते इत्यर्थे अण् प्रत्ययः भवति तत्र ठक् प्रत्ययः न विकल्पेन अण् प्रत्ययः भवति इति यदा भक्ताद् अण् अन्यतरस्याम् इति भक्ताद् अण् तदस्मै दीयते इति नियतम् इत्येव अर्थात् भक्ताद् भक्ताद् अन्यत् तद् भक्तम् अस्मै दीयते नियतम् इत्यर्थे भक्तशब्दाद् विकल्पेन अण् प्रत्ययः स्यात् पक्षे ठक् प्रत्ययः अपि स्यात् अग्रे गच्छामः भक्तम् अस्मै नियतं दीयते तत्र नियुक्तः इति तर्हि तत्र नियुक्तः इत्यर्थे तस्य आकरिकः इति शब्दः भवति एकनिमेषः अकाराद् इति तत्र किमस्ति अकारान्ताद् ठन् अकारान्ताद् ठन् अकारान्ताद् ठन् इति अस्ति अकारान्त अकार इति शब्दः अकार इत्युक्ते यदा तत्र किमस्ति अगारः नाम देवागारः एवं भवति खलु देवस्थानम् इत्यादि अर्थात् देवमन्दिरम् इत्यादि तत्र तस्मिन् अर्थे अगार इति शब्दः यस्य शब्दस्य अन्ते भवति अकारान्त शब्दः तस्मात् ठन् प्रत्ययः भवति यदा नियुक्तः इत्यर्थे नियुक्तः इत्यर्थः तत्र नियुक्तः इति अनुवर्तते तत्र नियुक्तः इति शब्दः अनुवर्तते परन्तु कथं भवति रूपं भवति कथमस्ति तस्य प्रक्रियां पश्यामः तत्र एवमस्ति निषिद्धदेशकालवाचकात् ठक् स्यात् अध्येतरि यत्र निषिद्धस्थाने उपविश्य कोऽपि अदेशकालः अदेशकालः इति निषिद्धस्थानं निषिद्धकालः निषिद्धस्थानं निषिद्धकालः यदा तदेव निषिद्धदेशकालवाचकात् यत्र अध्ययनार्थं योग्यं स्थानं नास्ति अथवा अध्ययनार्थं योग्यः कालः नास्ति इति द्विधा अपि किं भवति तद् यः करोति अनन्तरं तत्रैव उपविश्य करोति चेत् तद् तस्मात् किं भवति तत्र यत्र स्थानं वा कालः वा देशः वा तद्वाचकात् शब्दात् ठक् प्रत्ययः भवति तस्य कर्तुः कर्ता इत्यर्थे अर्थात् यः यदा उदाहरणं पश्यतु श्मशाने अधीते इति श्माशानिकः श्मशाने अधीते इति श्मशानमिति निषिद्धदेशः अध्ययनाय तर्हि अध्ययनविषयक निषिद्धदेशः निषिद्धकालवाचकशब्दः तस्मात् ठक् प्रत्ययः भवति तत्र श्मशाने अधीते इति श्माशानिकः चतुर्दश्याम् अधीते इति चातुर्दर्शिकः तत् कालवाचकः कालवाचकः एवमस्ति अस्तु
चतुर्दश्याम् अधीते इति चतुर्दशी श्मशान शब्दात् ठक् प्रत्ययः भवति चेत् आदिवृद्धि इत्यादिकं भूत्वा श्मशानिकः। तदनन्तरं पुनः किम् अस्ति उदाहरणाय इदानीं स्पष्टमस्ति खलु तत्र यत्र कठिनशब्दः अन्ते भवति वंशकठिनम् इत्यादि। पुनः द्वितीयः शब्दः प्रस्तरशब्दः प्रस्तावशब्दः। तृतीयः शब्दः संस्थानशब्दः। येभ्यः सप्तम्यन्तेभ्यः किं भवति ठक् स्यात् इत्यर्थः। ठग् इत्यर्थः। वंशकठिनशब्दं विवृणोति। तत्र वंशशब्दस्य विषये वदति। किं वंशाः नाम वेणवः। वंशः नाम वेणु इति उच्यते न, वेणु बास् बास् इति। वंशाः वेणवः। कठिनाः यस्मिन् देशे। कठिनाः अर्थात् तत्र अधिकं बहुशः तत्र वेणवः सन्ति यस्मिन् देशे। यदा वंशानां वनं तादृशं तत्र यथेष्टं वंशाः भवन्ति इति वंशकठिनाः इति प्रयोगः। वंशकठिनाः इति प्रयोगः। वंशकठिनाः यस्मिन् देशे स वंशकठिनः। सः वंशकठिनः। वंशकठिनः तत्र तस्मिन् देशे या क्रिया तत् यथा अनुष्ठेया तां तथैव अनुतिष्ठति इत्यर्थः। अर्थात् तस्मिन् देशे या क्रिया करणीया अस्ति यथा अनुष्ठेया तां तथैव अनुतिष्ठति इत्यर्थः। अर्थात् योग्यरूपेण सः कार्यं करोति इति अर्थः। वंशाः कठिनाः यस्मिन् देशे सः वंशकठिनः। तादृशवंशकठिने स्थाने यः कार्यं करोति व्यवस्थितरूपेण व्यवहरति सः कः भवति? सः कः भवति? वांशकठिनः इति प्रस्थाने व्यवहरति। निकटे वसति। निकटे वसति इति सूत्रं। निकटे वसति इति सूत्रस्य नैकटिकः भिक्षुः। निकटे वसति इत्यर्थे ठक् प्रत्ययः भवति। अस्मिन् अर्थे सप्तम्यन्तात् निकटशब्दात् ठक् इत्यर्थः। कस्मिन् अर्थे? अस्मिन् अर्थे इत्युक्ते वसति इत्यर्थे सप्तम्यन्तात् निकटशब्दात् ठक् इत्यर्थः। ठक् इत्यर्थः। तर्हि तत्र अस्तु नैकटिकः इति शब्दः। नैकटिकः इति शब्दः भवति। नैकटिकः निकटशब्दात् निकटे वसति इत्यर्थे निकटशब्दात् ठक् प्रत्यये नैकटिकः इकादेशे आदिवृत्तौ नैकटिकः इति। आवसथात् ष्ठल् इति अग्रिमं सूत्रम्। तत्र आवसथात् इति। आवसथात् इत्युक्ते कः अर्थः? आवसथे वसति इति वदति। तत्र आवसथं नाम लघुकुटीरः। कुटीरः भवति खलु लघु, तद् आवसथ इति शब्देन उच्यते। आवसथात् ठल् इति। आवसथे वसति इत्यर्थे किं भवति? ष्ठल् प्रत्ययः भवति इत्यर्थः। तत्र वसति इत्यर्थे आवसथात् सप्तम्यन्तात् ष्ठल् इत्यर्थः। ष्ठल् प्रत्यये शकारः इत् भवति, लकारः इत् भवति, ठ इति अवशिष्यते। षकार इति भवन्तः जानन्ति, षिद्गौरादिभ्यश्च इति स्त्रीप्रत्ययनिमित्तम्। अनन्तरं किमस्ति? तर्हि तत्र वसति इत्यर्थे आवसथात्
सप्तम्यन्ताद् ष्ठल् इत्यर्थः। आवसथं गृहम्, आवसथं नाम गृहम् इत्यर्थः। आवसथमिति कुटीरः गृहम् इत्यर्थः। षित्वं ङीषर्थम्। तर्हि कः कस्मिन् अर्थे आवसथिकी इति, आवसथिकी इति अस्ति। आवसथिकी इत्युक्ते षित्वाद् ङीषु भवति तत्र। आवसथ शब्दः, आवसथ शब्दाद् ष्ठल् प्रत्ययः, आदिवृद्धि इति विषयः नास्ति तत्र अस्ति, तत्र लप् ल अस्ति लिप् तेन न भवति, परन्तु तत्र वृद्धि शब्दवर्णः अस्ति। आवसथ इक, आवसथ इक यस्येति चेत् अकारलोपः, आवसथ इक आवसथ आवसतिक, तत्र पुनः ङीष् प्रत्यये स्त्रीत्वविवक्षायां तत्र ङीष् प्रत्यये आवसथिकी इति रूपं भवति। तत्र षित् कुत्र कुत्र भवति इति एक श्लोकवार्तिकेन तत्र उच्यते। अग्रिम एतदन्तिम श्लोकवार्तिकम्। आकर्षात् पर्पादेर्भस्त्रादिभ्य कुसीदसूत्राच्च आवसदात् किसरादेः षितः षडेदे ठगधिकारे। ठगधिकारे षित् प्रत्ययाः के सन्ति इति तत्र उच्यते। षित् प्रत्यये तत्र के भवन्ति इति तत्र उक्तं। तत्र किं किं भवति तत्र किम् अस्ति इति मनोरमायां विवरणं दत्तमस्ति। किसरादेः इत्यनेन किसरादिभ्यः अच्छा तत्र उभयत्रापि अस्ति, तत्रापि किञ्चित् अस्ति तस्य। अस्तु पश्यतु, तत्र आकर्षात् ठल्, आकर्षादित्यादि श्लोकवार्तिकं प्राग्वहतेः ष्ठक् इत्यादौ ठगिति वा ष्ठगिति वा छेदः इति संशयनिवृत्त्यर्थम् आकर्षात् ठल् इति सूत्रभाष्ये पठितम् इति। तत्र ठल् विषयः नास्ति, आकर्षात् ठल्, तत्र आकर्षात् ठल् इति सूत्रभाष्ये पठितं। तत्र आकर्षात् इत्यनेन आकर्षात् ठल् इति सूत्रं विवक्षितं। तत्र पश्यतु, अत्र एतस्मिन् आकर्षात् इति अत्र श्लोकवार्तिके अस्ति। श्लोकवार्तिके आकर्षात् इति शब्दस्य आशयः आकर्षात् ष्ठल् इति सूत्रं। पर्पादिभ्यः इत्यनेन पर्पादिभ्यः ष्ठन् इति सूत्रं विवक्षितं। तर्हि आकर्ष पर्पादि, पुनः भस्त्रादिभ्यः इत्यनेन किमस्ति, भस्त्रादिभ्यः ष्ठन् इति सूत्रं विवक्षितं। कुसीदसूत्रं, कुसीदसूत्र इत्यनेन कुसीद दशैकादशा ष्ठन् ष्ठचौ इति सूत्रं विवक्षितम्। आवसथादित्यनेन आवसथा ष्ठल् इति सूत्रं विवक्षितं। पुनः किसरादेः सुगन्धद्रव्यं, किसरादेः इत्यनेन किसरादिभ्यः ष्ठन् इति सूत्रं विवक्षितं। प्राग्वगदे ष्ठक् इत्यधिकारे एतैः सूत्रैः विहिताः षट् प्रत्ययाः षित इत्यर्थः इति। तर्हि एवं षड् सूत्राणि सप्त प्रत्ययाः। तत्र सूत्राभिप्रायं षट्त्वं विवक्षितमस्ति, प्रत्ययाभिप्रायं षट्त्वं न। प्रत्ययाः तु सप्त भवन्ति, कारणम् एकस्मिन् सूत्रे प्रत्ययद्वयमस्ति। एकस्मिन् सूत्रे प्रत्ययद्वयमस्ति। तर्हि अत्र षट्कम् इति किमर्थम् उक्तम् इति, षडेदे ठगधिकारे इति षड् इति सूत्राभिप्रायेण उच्यते। तत्र सूत्राणाम् अभिप्रायः तत्र, अर्थात् षड् सूत्राणि सप्त प्रत्ययाः। एकत्र प्रत्ययद्वयमस्ति खलु पूर्वसूत्रे। कुत्र अस्ति, कुसीद, कुसीद, तत्र कुसीद दशैकादशात् ष्ठन् प्रत्ययः अपि अस्ति, ष्ठच् प्रत्ययः अपि अस्ति। एवं विवरणमस्ति। षडिति सूत्रषट्केन विहिताः इत्यर्थः, प्रत्ययास्तु सप्त इति तद्धिते ठकधिकारप्रकरणं समाप्तम्।
तत्र इदानीं किं प्रकरणमस्ति प्राग्हितीयप्रकरणम् इति अस्ति प्राग्हितीयप्रकरणम् अहं पश्यामि भवतां सर्वेषां कृते अग्रिमपुस्तकस्य टेक्स्ट् अपि भवतां हस्ते अस्ति खलु प्रेषितमस्ति इति मन्ये येषां हस्ते कौमुदी तु भवतां हस्ते भवत्येव अस्तु समयः अस्ति वस्तुतः वयं किञ्चित् अग्रे गच्छामः न 10 निमेषाः सन्ति पठामः न किं भवन्तः किम् अथवा किञ्चित् वदामि एकम् एकं सूत्रद्वयं प्रष्टुं शक्यते अरे प्राग् एतद् भवति प्राग्हिताद् यत् इति अग्रिमं सूत्रं प्राग्हिताद् यत् तस्मै हितम् इति एकं सूत्रम् आयाति 1665 तावत् पर्यन्तं तदेव तत्सूत्रात् पूर्वसूत्रपर्यन्तं प्राक् हितात् अत्र अत्र यदा पूर्वसूत्रे ठक् प्रत्ययः आसीत् अत्र यत् प्रत्ययः अस्ति सामान्यरूपेण उत्सर्गरूपेण यत् प्रत्ययः भवति तद् कदा पर्यन्तम् एतस्य अधिकारः भवति तस्मै हितम् इति सूत्रात् पूर्वसूत्रपर्यन्तम् तस्मै हितम् इति तस्य सूत्रात् पूर्वसूत्रपर्यन्तम् इत्युक्ते अत्र तस्य प्राग्हितम् इति सूत्रस्य का संख्या अस्ति भावे च इति पर्यन्तं भवति सामान्यतः भावे च 44144 44144 भवति इदानीं 4475 अस्ति 144 भावे तदेव सूत्रं स्यात् तस्मै हितम् इति सूत्रात् पूर्वसूत्रम् इत्युक्ते एकनिमेषः भावे द्रष्टव्यं भवति तदेव भावे भावे च इति सूत्रपर्यन्तं स्यात् तावत्पर्यन्तं किम् अधिक्रियते यत् अधिक्रियते यत् अधिकारः अस्ति तावत्पर्यन्तं यत् प्रत्ययः भवति ठक् अधिकारः समाप्तः इदानीं यत् अधिकारः अस्ति इतः यत् अधिकारः अस्ति यत् अधिकारः अस्ति तर्हि कथं भवति इति अग्रे पश्यामः तत्र प्राग्हिताद् यत् इति तत्र अधिकविवरणं करणीयं नास्ति हितात् प्राक् यत् इति तावदेव विवरणं करणीयमस्ति हितशब्दः तत्घटितसूत्रपरः तदा तस्मै हितमिति इति तत्र अधिकारसूत्रमस्ति तदधिकारोत्तरं तत्र अग्रे गच्छामः वयं विधि इति वदति परन्तु यत् इति विधि अधिकार इति द्वयमपि तत्र भवति एतद् अग्रेपि अधिक्रियते खलु अधिकारसूत्रमित्येव अहं पश्यामि एतत् तस्मै हितम् इत्यतः प्राग् अधिक्रियते तद्वहति रथयुगप्रासङ्गम् इति अग्रिमं सूत्रं तद्वहति रथयुगप्रासङ्गम् इति सूत्रं तद्वहति रथयुगप्रासङ्गम् इति तत्र एवमस्ति रथादि वहति इत्यर्थे द्वितीयान्तात् रथयुगप्रासङ्ग इति त्रयात् यत् स्यात् इत्यर्थः रथादि वहति इत्यर्थे द्वितीयान्तात् के शब्दाः रथ युग प्रासङ्ग इति शब्दत्रयम् तेभ्यः शब्देभ्यः
तेभ्यः शब्देभ्यः किं भवति यत् प्रत्ययः भवति इत्यर्थः यत् प्रत्ययः यदा रथं वहति इति रथ्यः रथं वहति इति रथ्यः यदि रथशब्दात् अश्वः इत्यर्थः अथवा अश्वः वा वृषभः वा यत्किमपि रथं वहति रथं वहति इति तत्र एवमस्ति किमपि वा भवितुमर्हति रथं यः नयति अश्वः अपि भवति वृषभः अपि भवति यत्किमपि भवति रथ्यः तत्र पुनः युगं भवति वहति इति युग्यः यत् प्रत्ययः यत् प्रत्यय प्रक्रिया तु वक्तव्यं नास्ति न यस्य यदि रथ यत् यस्य यदि च इति अकारलोपः रथ या रथ्या तावदेव युगया युगया युग्य युगं नाम तदस्ति खलु यदा यदा तत्र यत्र यत्र किं भवति यत्र बन्धनं करोति तस्य तदा पञ्चतन्त्रे वयं दृष्टवन्तः न सः सञ्जीवकः युगं त्यक्त्वा गतवान् इति वदति तत्र तत्र युगम् इति तत्र यस्य यत्र बन्धनं करोति युगः इति युग्यं भवति इति प्रासङ्गः नाम वत्सानां दमनकाले स्कन्धे यत् काष्ठम् आसज्यते स प्रासङ्गः तं वहति इति प्रासङ्ग्यः वत्सानां दमनकाले तत्र किमस्ति प्रासङ्ग नाम तत्र शिक्षणं भवति वत्सानां यदा रथवाहनाय तत्र प्रशिक्षणं भवति तर्हि एकस्मिन् पार्श्वे कश्चन शिक्षितः अश्वः वा वृषभः स्यात् अपरस्मिन् पार्श्वे यस्य शिक्षणं करणीयं तं योजयति तस्योपरि एकं स्थापयति काष्ठं स्थापयति तत् काष्ठं स्थापयित्वा द्वयोः अनन्तरं तस्य शिक्षणं चालयति तत् काष्ठमस्ति काष्ठम् आसज्यते स प्रासङ्गः तस्य नाम अस्ति प्रासङ्गः इति यदा साक्षात् वृषभम् अथवा अश्वं वा याने बन्धनं कर्तुं न शक्नोति तस्य प्रशिक्षणं करणीयं भवति तर्हि तस्य प्रशिक्षणं कथं करोति यः शिक्षितः अश्वः वा वृषभः भवति तेन सह एतस्य बन्धनं करोति तदा एषः अपि शिक्षितः भवति तदेव दमनकालः इति दमनकालः इत्युक्ते वस्तुतः प्रशिक्षणकालः इति अर्थः अत्र तर्हि प्रसङ्गं वहति प्रासङ्गं वहति इत्यर्थे प्रासङ्गशब्दात् यत् प्रत्ययः प्रासङ्ग यत् यस्य इति चेत् अकारलोपे प्रासङ्ग्य इति शब्दः प्रासङ्ग्य इति शब्दः प्रासङ्ग्यः इति शब्दः पश्यामि इदानीं वयम् अत्र तिष्ठामः अनन्तरं सूत्रद्वयं मिलित्वा वक्तव्यमस्ति धुरो यठञौ तदनन्तरं पुनः न पुकुर्चुराम् इति पकुर्चुराम् इति सूत्रद्वयं मिलित्वा वक्तव्यं तेन कारणेन इदानीं वयं तिष्ठामः अत्र